गणेशपुराणम् उपासनाखण्ड पंचसप्ततितमोऽध्यायः। राजा शूरसेनेन चतुर्थी व्रताचरणं तत्फलञ्च। क उवाच श्रुत्वा दृष्ट्वा शूरसेनो महीमानं व्रतोद्भवम् स्वयं कर्तुं मणाप्राह वसिष्ठं मुनिपुङ्गवम्। राजोवाच मुहूर्तं वद संकष्टे चतुर्थी व्रतहेतवे व्रतं कर्तुम् इच्छामि सद्य प्रत्ययकारकम्। वसिष्ठ उवाच माघे कृष्णे भौमवारे कुरुष्व व्रतमुत्तमम् सर्वसिद्धिकरं सर्वकामदं राजसत्तमम्। ब्रह्मोवाच राजा संभृतसंभारः सपत्नीकोऽतिभक्तिमान् अचिरेणैव सम्प्राप्ते वसिष्ठोक्तदिने शुभे प्रारीप्समाण संकष्टे चतुर्थी व्रतमुत्तमम् प्राप्तस्नानं विधायाथ नित्यकर्म समाप्य च गणेशं पूजयित्वैव स्वस्ति वाच्ये द्विजर्षभान् पूजयित्वा वसिष्ठं स ततोऽनुज्ञां समाप्य च गणेशे मन आधाय तन्नाम जप तत्परः एकाङ्गुष्ठस्थितस्तावत् यावदस्तमीयाद्रविः पुनः स्नानं चकाराशो सायं सन्ध्यामुपास्य च प्रारभत्पूजनं सम्यक् वसिष्ठेन समन्वितः महामण्डपिकां कृत्वा कदलीस्तम्भमण्डितां नानालङ्कारवस्त्राढ्यां छत्रचामरशोभिताम् आदर्शपक्तिरुचिरां पुष्पमाला विभूषितां नानामणिप्रभायुक्तां दीपमाला विराजिताम् तन्मध्ये स्वर्णकलशे स्थापयित्वा गजाननीं सौवर्णीं प्रतिमां चारो सर्वावयवसुन्दरां नानालङ्काररुचिरां नानारत्नविभूषितां पठत्सु द्विजमुख्येश गायत्सु गायकेषु च नदत्सु सर्वतुर्येषु नृत्यत्सु नर्तकेषु च वैदिकैश्चैव पौराणैस्तां मूर्तिं समपूजयत् उपचारे षोडशभिः पञ्चामृतपुरःसरम् मोदकापूपलड्डुक पायसान्नं सशर्करम् नानाव्यञ्जनशोभाढ्यं पञ्चामृतसमन्वितं नैवेद्यं पुरतस्ताप्य जलं च चारुगन्धयोक् समर्पयामास नृपो गजाननसुतुष्टये फलानि पूगताम्बूलं दक्षिणां रत्नकाञ्चनीं दूर्वां निराजनं मन्त्र पुष्पाञ्जलीननेकधा तिथये गणनाथाय चन्द्रायार्घ्यं ददावथ ब्राह्मणान् पूजयामास सादरं चाप्ये बुभुजत्
अयूतं ददौ तेभ्यो वस्त्रालङ्कारदक्षिणाः ततः सुहृद्बन्धुयुतः स्वयं च बुभुजे नृपः रात्रौ जागरणं चक्रे गीतवाद्ये कथादिभिः प्रभाते विमले स्नात्वा पुनः सम्पूज्ये पूर्ववत् मूर्तिं तां गणनाथस्य वसिष्ठाय स दक्षिणाम् सोपस्करां ददौ राजा ततस्तुष्टो गजाननः विमानं प्रेषयामास सर्वसम्पद्विराजितम् तद्दूते स्थापितस्तत्र गजाननस्वरूपवान् पश्यतां सर्वलोकानां मन आनन्दयन्मुहुः चलितो देवलोकाय राजा पुण्ये प्रभावतः तमोचुर्देवदूतास्ते गजाननस्वरूपिणः नानालङ्कारशोभाढ्या मुकुटाक्रान्तमस्तकाः विनायकेन तुष्टेन विमानं प्रेषितं तव त्वद्दर्शनात्सुख्यधृता ततो वयमुपागताः इति तद्वचनं श्रुत्वा मुमुचाश्रूणि भूमिपः जगाद गद्गिरा रोमाञ्चाञ्चितविग्रहः तानुवाच ततो राजा शूरसेन स्मयन्निव अव्यक्तस्य प्रमेयस्य नितस्य जगदीशितुः वाङ्मनो गोचरस्यापि न हेतुर्मम दर्शने न समर्थाश्च यं वेदाः शास्त्राणि च निरूपितं यं च स्मरन्ति सततं केशाद्य देवतागणाः तेनाहं चेत् स्मृता दूतास्तर्हि भाग्यं महन्मम इत्याकर्ण्यतो तद्वाक्यं दूता उच्च पुनर्नृपम् न जानीमो वयं राजन् भक्तानां महिमा कथं निर्गुणं यन्निराकारं येन साकारतामियात् राजोवाच एका मे महती वाञ्छा तुष्टे देवे भवत्सु च तुष्टेषु नगरीं हित्वा कथं यायां गजाननम् न भक्षितं विना यतैर्मया हालाहलं क्वचित् स कथं परमानन्दं भोक्ष्यं एतैर्विना नघाः पुनरोचुश्च तं दूतास्त्वदिच्छां परिपूर्यताम् न चेत् गजाननक्रोधात् ताडयिष्यति नोऽखिलान् ब्रह्मोवाच ततः सर्वजनं नेतुं विमाने निदधुक्षणात् चतुराकरजा ब्रह्मन् निक्षिप्ता सर्वजन्तवः सर्वे दिव्याम्बरा दिव्ये वस्त्रालङ्कारशोभिनः ओचु परस्परं सर्वे किमेतदद्भुतं महत् अस्माभिर्न कृतं पुण्यं विमानं कथमीदृशम् अपरे चाब्रुवंस्तत्र राजपुण्ये बलादिदम् यथा निधि बलाद्धातुं मात्रस्य हाटकं भवेत् अतिपापे यथा साधु वचसा सिद्धिमाप्नुयात् तथैव राजपुण्येन वयं सर्वे समुद्धृताः ततो वैनायका दूता गतिमूर्ध्वामकल्पयन्
जडीभूतं विमानं तन्नोदतिष्ठन् महीतलात् तत संशयितं सर्वं कथमित्तद्दिवं व्रजेत् ऊचु परस्परं लोका निर्दैवस्य निधि कुतः आरुरुक्षेत कथं भिक्षापात्रं शिक्यं महत्तरम् ददृशो सर्वतः केचित् कुष्ठिदृष्टिपथं गतः उवाच कश्चिद् राजानं कुष्ठिनं त्वमिमं त्यज आस्मिन्नधो गते यानं मूर्ध्वमित्तद्भविष्यति शूरसेन उवाचैतान् दूतांस्तं त्यक्तुमिच्छतः अहं पाप समाचारस्त्याज्योणीय इमे किलाः अथवा कथ्यतामस्य पूर्वपापं च जन्म च मत्स्नेहात् सर्ववेतृत्वात् उपायं कृपयापि च दूताऊचु न कार्या नृपते चिन्ता वदिष्यामो वयं तव जन्म पापमुपायं च कुष्ठिनो दुष्टकर्म च जन्म पापमुपायं च कुष्ठिनो दुष्टकर्म च इति श्रीगणेशपुराण उपासनाखण्डे 75तमोऽध्यायः।